नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोतयिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यातयिषु शिवतमा शिवम् बभूवते धनुः शिवासरव्यायातवतया नो रुद्रमृडय याते रुद्रशिवा तनोरघोरापापकाशिने तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसेः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरु माहि गुंसे पुरुषम् जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगथ यक्ष्मगुं सुमना असदो अध्यवोचदधि भक्ता प्रथमो दैव्याभिषगो अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणभुत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु सिता सहस्रसो वैशागुम्भेणैमहे असव्योपसर्पति नीलग्रीवो विलोहितः उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सधृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमभयो रात्रियोर्ज्याम् याश्च ते हस्तयिषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षस्य ते शुधे निशीर्य शैल्यानाम् मुखा शिवो नः सुमना भव विद्यम् धनुः कपर्दिनो विशल्यो बाणवागुम्भुता अनेशन्नः शेषव आभुरस्य निषङ्गदिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुज नमस्ते अस्त्वायुधायानातताय दुष्टवे उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् नृणक्तो विश्वतः अथो य इषुदिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्मिञ्जराय विषीमते पथीनाम् पतये नमो बभ्रुषाय व्याधिने नानाम् पतये नमो हरिकेशायोपभीतिरे पुष्टानाम् पतये नमो भवस्य हेचै जगताम् पतये नमो रुद्राय तथा विरेक्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वदानाम् पतये नमो नमः रोहिताय स्थपतये वृक्षाणाम् पतये नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पतये नमो नमः पुत्रभीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्थेनानाम् पतये नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो वञ्चते परिवञ्चते सायोनाम् पतये नमो निचेरवे परिचयारण्यानाम् पतये नमो स्रुकाभिभ्यो जिगागुंसद्भ्यो मुष्णताम् पतये नमोऽसि मद्भ्यो नक्तञ्जरभ्रप्रवृन्दानाम् पतये नमो उष्णेक्षिणे गिरिचराय कुलुञ्चानाम् पतये नमो नमः इषुमद्भ्यो दन्द्वाविभ्यश्च वो नमो आतन्पानेभ्यः प्रतिददानेभ्यश्च वो नमो आयच्छद्भ्यो विसृजद्भ्यश्च वो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो आसीनेभ्यश्च यानेभ्यश्च वो नमो स्वमद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो सभाभ्यः
सभापतिभ्यश्च वो नमो अश्वेभ्योऽस्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविद्यन्तीभ्यश्च वो नमो उगणाभ्यस्तृगुम्हरेभ्यश्च वो नमो वृक्षेभ्यो कृत्सपतिभ्यश्च वो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यः रथपतिभ्यश्च वो नमः सेनाभ्यश्चेनानिभ्यश्च वो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः इषुगुर्भ्यो दन्वगुर्भ्यश्च वो नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च पिबिष्टाय च नमो मेढुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आसवेशाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्ध्रियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः गुर्वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नम आशुचेनाय च आशुरथाय च नमः सोराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्टवे च प्रमुर्षाय च नमो दूताहि च प्रहिताय च नमो निषङ्गिने चेषु धिमते च नमस्तेष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः स्तुत्याय च मथ्याय नमः काट्याय च नीप्याय च नमः सोज्याय च रस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च पट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः गीत्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हर ओम हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वथाय च दूरे वथाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्च्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाज्याय च नमः शिष्याय च पेन्याय च नमः शिखत्याय च प्रभाख्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो ह्रय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोल्लप्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पर्ण्याय च पर्णसज्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आखिददे च प्रखिददे च नमो भक्तिरिकेभ्यो देवानागुंहृदयेभ्यो नमो भिक्षेणकेभ्यो नमो विचन्वत्केभ्यो नमः आनिहतेभ्यो नमः आमीभत्केभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां वसूनामाभिर्मा रोमो येषां किञ्चनामवतो या ते रुद्रशिवा तनो शिवा विश्वाह भेषजे
शिवा रुद्रस्य भेषति तया नो मृडजेवसे इमागुम् रुद्राय तवसे कपर्दिने क्षेद्वीराय प्रभरामहे मतिम् यथा नस्यमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन् अनातुरम् मृडानो रुद्रोतनो मयस्कुभिक्षेद्वीराय नमसा विधेमते यश्चन्द्रयोश्च मनुरायजेऽपि ततदस्यामतवरुद्धप्रणीतौ मानो महातमतमानो अर्भकम् मानवुक्षन्तमतमानवुक्षितम् मानो पथे पितरम् वोत मातरम् प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषुमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितोऽवधिर्विष्मन्तो नमसा विधेमते आराते गोग्नभुतपूरुषज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अथिजदेव ब्रूह्यराजनस्यर्म यच्छद्रुवाः स्तुहि श्रुतङ्गर्त सदम् विमानम् मृगन्न भेवम् उपहर्तृमुग्नम् मुडाचरिद्रे रुद्रस्तवानो अन्यन्ते अस्मिन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिर्खायोः नमस्तिरामगवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृळया मेढुस्तमशिवतमः शिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचर पिनाकम् बिभ्रदागहि विकिरीत विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेतयोऽन्यस्मन्निपवन्तु ताः सहस्राणि सहस्रदा बाह्वोस्तव एतयः तासामीशानो भगवः पराचीनामुखा कृधे सहस्राणि सहस्रसो ये रुद्राधिभूम्याम् तेषागुम् सहस्रयोजने बधन्वानि तन्मसि अस्मिन् महच्चर्णवेऽन्तरिक्षे भवा अथि नीलग्रीवासि दिगन्ठाः सर्वा धक्षमाचराः नीलग्रीवासि दिगन्ठादिवगुम् रुद्रावपसृताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकासः कपर्दिनः ये अन्येषु विविजन्ति मात्रेषु विपतो जनानो ये पथाम्बतिरक्षयैलपुरायव्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्याम् ये अन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षविश्वस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचे दशोदे चेतसोर्त्वास्तेभ्यो नमस्ते नो मुडयन्तु तेयम् विष्णो यश्च नो द्वेषितम् भोजम् भेददामि त्र्यम्बकम् विजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारकवबन्धनार्मुक्षोर्मुक्षे यमामृतात् यो रुद्रो अग्नो यो अप्सयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि श्रीषु सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्षामहे सौमनसाय रुद्रम् नमोभिर्देवमसुरम् दुवस्य अयम् मे हस्तो भगवान् अयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शरः एते सहस्रमैतम् पाशामूर्चो मर्त्याय हन्तवे तान्यज्ञस्य माया सर्वानवययामहे मूर्च्छवे स्वाहा मूर्च्छवे स्वाहा प्राणानाम् ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि मम सर्वापमृत्युर्नस्य द्वायुर्वर्धताम् ॐ शान्तिः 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 हरिः ओम् अज्ञा विष्णो स्वजोषसेवा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रशवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे श्रुश्च मे चित्तम् च आधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च ओजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्ठ्यम् च आधिपत्यम् च मे मन्यु
मनसि लसतु मम नित्यं मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा जल जनयन विधिनमुचिहरण मुख विबुध विनुत पद पद्मा जल जनयन विधिनमुचिहरण मुख विबुध विनुत पद पद्मा विबुध विनुत पद पद्मा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा भुजगशयन भव मदन जनक मम जनन मरण भयहारी भुजगशयन भव मदन जनक मम जनन मरण भयहारी जनन मरण भयहारी मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा शङ्खचक्रधर दुष्टदैत्यहर सर्वलोकशरणा शङ्खचक्रधर दुष्टदैत्यहर सर्वलोकशरणा सर्वलोकशरणा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा अगणित गुणगण शरण शरणद विदलित सुरलिपुजाला अगणित गुणगण शरण शरणद विदलित सुरलिपुजाला विदलित सुरलिपुजाला मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा भक्तवर्यमिह भूरि करुणाय पाहि भारती तीर्थं भक्तवर्यमिह भूरि करुणाय पाहि भारती तीर्थं पाहि भारती तीर्थं गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यं गरुडगमन तव चरणकमलमिह मनसि लसतु मम नित्यं मनसि लसतु मम नित्यं मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा मम तापमपा गुरुदेवा मम पापमपा गुरुदेवा
సంతోషంగా ఆడి గ్రహణము చేసే పరమేశుడు కన్యాదానము చేసిరి సంతోషంగా ఆడి గ్రహణము చేసే పరమేశుడు పార్వతి పరమేశ్వర కళ్యాణము పరమ వైభోగమీ కళ్యాణము పరమ వైభోగము ఈ కళ్యాణము పార్వతీ ప్రేమ తలంబ్రాలుగా పార్వతీ ప్రేమ తలంబ్రాలుగా కురిసెను ఆ శివుని శిరసు పైన పార్వతీ ప్రేమ తలంబ్రాలుగా కురిసెను ఆ శివుని శిరసు పైన గాంచుట అందరికీ కడువేడుక గాంచుట అందరికీ కడువేడుక అందరూ మురిసిరి ఆనందంగా గాంచుట అందరికీ కడువేడుక అందరూ మురిసిరి ఆనందంగా పార్వతి పరమేశ్వర కళ్యాణము పరమ వైభోగమీ కళ్యాణము పార్వతి పరమేశ్వర కళ్యాణము పరమ వైభోగమీ కళ్యాణము పరమ వైభోగము ఈ కళ్యాణము మేము చేసే వీడియోస్ మీ మొబైల్కి నోటిఫికేషన్స్గా రావాలంటే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం పిల్లలార పెద్దలార ముక్కోటి దేవతలార చూడగరారండి తనివి తీరా శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం పెద్ద గ్రామ దేవతొచ్చి పారాణి దిద్దింది చిన్న గ్రామ దేవతొచ్చి చీర సారెలిచ్చింది భూదేవి కదలి వచ్చి బాసికం కట్టింది నెల పొడుపున చంద్రుడొచ్చి తిలకంగా మారాడు ఆ రుద్ర చుక్క వచ్చి బుగ్గన చుక్కైనది ఆ రుద్ర చుక్క వచ్చి బుగ్గన చుక్కైనది
ప్రకృతియే పరవశించి పూదండగా మారెను. ప్రకృతియే పరవశించి పూదండగా మారెను. మాంగళ్యం తంతునానేనా మమ జీవన హేతునా కంఠే బధ్నామి శుభగే త్వం జీవ శరదాం శతం. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం. కోరి కోరి తెచ్చుకున్న వరుడే ఈశ్వరుడు. ఎన్నటికీ ఈ బంధము వీడిపోనే పోదు. సూర్యుడే దిగి వచ్చి అగ్నిగుండమయ్యాడు. ఆకాశ తారలన్నీ తలంబ్రాలుగా మారెను. మేఘాల బురుముల ధ్వని మేళ తాళమాయెను. మేఘాల బురుముల ధ్వని మేళ తాళమాయెను. మగవాడిలో సగభాగము ఇల్లాలికి అంకితం. ఈ సత్యం తెలిపేదే అర్ధనారీశ్వరం. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం. పిల్లలార పెద్దలార ముక్కోటి దేవతలార చూడగరారండి తనివి తీరా. శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం. శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం. శివ పార్వతి కళ్యాణం లోకాలకు శుభకార్యం. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం. చూడలేని కళ్ళు పాపిష్టి కళ్ళు చూసేని కళ్ళు పుణ్యాత్ముల కళ్ళు. చూడలేని కళ్ళు పాపిష్టి కళ్ళు చూసేని కళ్ళు పుణ్యాత్ముల కళ్ళు. పార్వతీ పరమేశ్వర కళ్యాణం కమనీయం కనువిందు ఆయనే ఈ లోకం భూలోకం.